चरणं शरणं गच्छामि। मयि मासाय मासिकपत्रम्। इदं P3Y मासिकपत्रस्य संस्कृतभाषायाम् अनुवादः अस्ति। P3Y शिक्षिका वा प्रेरका श्रीमती भारतीया महोदया तत्त्वावधाने कुर्वन् इदं मासिकपत्रम् 1 मई 2024 तारिकात् 1 जून 2024 तारिकापर्यन्तम् इदं सम्पूर्णमासं भवतः सर्वान् जनान् परमजीः शक्त्या महन्तः लाभः लभ्यन्ताम्। पत्रस्य पूर्वाणि 8 वाक्यानि सन्ति। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, मई मासस्य इदं मासिकपत्रे स्वशक्तिं यच्छ। अधुना इदं पत्रं कृत्वा इदं सम्पूर्णमासं महती सुखकारी भवतु इति भवन्तं निवेदनम् अस्ति। परम जी, इदम् आगामी मासं मम व्यापार वा जीविका हेतु अतीव सुखकारी भवतु। अतीव आय एधताम्, अभिवृद्धि एधताम्, यथोचित प्रकारेण धनार्जनं करवाणि, उचित प्रकारेण व्ययं करवाणि। किञ्चित् धनं सञ्चयं कृत्वा अर्जित धनस्य किञ्चित् मात्र धनं P3Y प्रचारे प्रसारे अपि व्ययं कर्तुं शक्नोमि। परिश्रमेण अर्जितं धनम् अपव्यये, औषधिशुल्के, चिकित्सकस्य शुल्के अपव्ययं न भवन्तु। एतदर्थं प्रति रविवासरे प्रातः 11 भूयमाना सजीव ऑनलाइन वा ऑफलाइन P3Y लक्ष्मी समृद्धि कक्षे अवश्यम् उपस्थिष्यामि। अपि च गूगल मीटे भूयमाना P3Y लक्ष्मी समृद्धि अनुसन्धान कक्षाम् उपस्थितं भूत्वा अहम् अतीव सुखिनः धनिनः भवामि इति शक्तिं प्रयच्छ। परम जी, अस्मिन् अक्षयतृतीया अवसरे भवान् मम गृहे आगच्छतु। मम परिवारे वा व्यापारे वर्तमानात् अधिकतमं सुख समृद्धि धन धान्य च एधेताम्। धन लाभ अवसराणि एधन्ताम्। आय वृद्धि अभिवृद्धि एधेताम्। आय वृद्धे उचित साधनानि एधन्ताम्। निमज्जितं धनं शीघ्रं प्रत्यावर्तत। आर्थिक विपदा दूरी भवतु। ऋणात् मुक्ति भवतु। एतदर्थं P3Y लक्षय तृतीया अवसरे 10 मई 2024 परमधामं मकान नंबर 1337 सेक्टर 19 फरीदाबाद नगरम् आगत्य यथाशक्ति भारतीमाजी करकमलेन परम प्रतीकं ग्रहीष्यामि अथवा कोरियर माध्यमेन क्रेष्यामि। भीषण ग्रीष्म तप्तवायु दुष्प्रभावेण रक्षार्थं निर्जलीकरणस्य सुरक्षार्थं परम रक्षक टच कार्डेन जलं निर्मित्य अधिकतमं जलं सेवनं करिष्यामि। आपदा विपदया सर्दी कासः कफः आदि संक्रामक विषाणुभिः ऋतोः संबंधी अन्य रोगेण सुरक्षार्थं रोग प्रतिरोधक क्षमताम् एधार्थं परम विभूतिं धारित्वा परम प्रतीकं परम शक्ति जलं स्नानजलेन सह मिश्रितं कृत्वा स्नानविधिं तथा भोजनम् अर्पणं विधिं प्रयोगं करिष्यामि। अपि च अन्य केनापि प्रकारस्य रोगेण सुरक्षार्थं 25 मई 2024 अन्त्ये रविवासरे सायं 7 P3Y मासिक रोग निवारण अनुसंधान कक्षाम् अवश्यम् उपस्थिष्यामि। परम जी, पितॄणाम् आशीर्वादम् अनुकूलता च परिवारे भवन्तु। बाधायुक्त कार्याणि शीघ्रं पूर्णं भवन्तु। पितरः तृप्तं भूत्वा वंशजनानाम् आशीर्वादं यच्छत्। अपि च केनापि प्रकारस्य पितृदोषात्, भाग्यदोषात्, परिस्थितिदोषात्, कुदृष्टिप्रभावात्, मायावीशक्तिप्रभावात्, विरोधिनां कुप्रभावात्, ग्रहदोषात्, वास्तुदोषात्, कालसर्पदोषात् निवारणार्थं P3Y सजीव अमावस्या कक्षां 7 मई 2024 अवश्यम् उपस्थिष्यामि। अधिकतमं लाभार्थं यथासंभव स्वगृहे P3Y अमावस्या गूगल मीट कक्षाम् आयोजनं करिष्यामि। परम जी, मह्यं शब्दानि यच्छ, वाणीं यच्छ, मनोबलं यच्छ। P3Y कृत्वा अहम्
आत्मविश्वासी भवानि, स्थिरबुद्धि भवानि। बहवः P3Y प्रचारं कृत्वा मम वाचन क्षमता एधै, येन अहम् अज्ञातेषु जनेषु अपि P3Y निमन्त्रणपत्रेण P3Y गुड्लक् कार्डेन आगामि 2 जून् महाशक्तिदिवसस्य अधिकतमं प्रचारं कर्तुं शक्नोमि, इच्छापूर्तिशक्तिं ग्रहीतुं शक्नोमि। अधिकतमं जनान् P3Y वेल्फेयर फाउण्डेशन यूट्यूब चैनल अथवा P3Y NCR इंडिया फेसबुक माध्यमेन प्रातः 11 सायं 7 च P3Y ऑनलाइन सजीव कक्षायां सूचनाम् अपि दास्यामि। जनान् चैनलम् अनुसरणं कर्तुं हेतु प्रोत्साहितं करिष्यामि। परंजी मया प्रशिक्षितानां जनानाम् अपि सर्वाः कार्याः सफलाः भवन्तु, येन परमजीयः पराशक्ति यशं सम्मानम् एधेतां मम अपि मानम् एधै। परमजी मम विद्यार्थी जीवनं तथा मम सन्तानानां जीवनवृत्ति भूरि सफलाः भवन्तु, सुखकारी भवन्तु। एतस्मिन् सत्रे अहम् अधिकतमम् आत्मविश्वासी भवामि। अध्यापकानां मित्राणां च अधिकतमं सहयोगं लभै। अध्ययने अतीव परिश्रमं कर्वाणि, प्रतिदिनं विद्यार्थिनिवेदनं पठामि च। मम मनोबलम् एधै, चित्तस्य एकाग्रता एधै, बुद्धिशक्ति स्मरणशक्ति च एधावहि। एतत् सत्रम् अतीव सफलं सुखकारीं च भवतु। P3Y मासिक कैलेण्डरानुसारे एतस्मिन् मासे भविष्यन् सर्वाः P3Y कुशल विद्यार्थी कक्षासु अनुसन्धानकक्षासु उपस्थितं भूत्वा स्वशक्तिं पुनर्सञ्चालितं करिष्यामि। मई मासे आगम्यमानाः अन्याः सर्वाः उत्सवाः P3Y कृत्वा भूरि सुखकारी भवन्तु इत्यर्थे एतस्मिन् मासे P3Y मासिक शिवरात्रि, P3Y पूर्णमासी कक्षा, P3Y एकादशी कक्षा, अन्य उत्सव कक्षासु अपि च P3Y मासिक पत्रिका कैलेण्डरानुसारे अवश्यम् उपस्थिष्यामि। परमजी भवतः कृपया अप्रैल मासम् अतीव सुखकारी अभवम् इत्यर्थे धन्यवाद परमजी, धन्यवाद परमजी, धन्यवाद परमजी। वर्ष 2024 अप्रैल मासस्य सर्वान् सुखद अनुभवान् धरोहर पुस्तिके लेखिष्यामि। दृश्य अथवा श्रवण इलेक्ट्रॉनिक माध्यमेन समूहे प्रसारितं कृत्वा प्रचारशक्तिं लब्धिष्यामि। परमजी नियमित P3Y कृत्वा एतद् मई मासम् अपि पूर्वमासेनापि अधिकतमं सुखकारी भवतु, इदं मम इच्छां पूरयेत्। 10मे वाक्ये वदिष्यन्ति, इच्छा पूर्णा भविता एव पकरे भेंट राशि, यस्मिन् अपि मुद्रा भवान् अर्जनं करोति स्वयं निर्धारितं कुरु, परमज्यै दास्यामि, जलम् अर्पणं करिष्यामि, पुष्पम् अर्पणं करिष्यामि। 11 वाक्ये वदिष्यन्ति, इच्छा पूर्णा भविता एव एतस्मिन् मासे 11 नवीनानां जनानां केनापि माध्यमेन P3Y प्रशिक्षयामि। परमज्यै निवेदनं करिष्यामि यत् एतस्मिन् मई मासस्य भवतः तथा मयि सर्वान् सुखदिच्छान् शीघ्रं पूर्णं भवन्तु। चरणं शरणं गच्छामि।